येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। गतदिवसे वयं स्त्रियाम् इति अधिकारसूत्रविषये चर्चां कृतवन्तः। तदनन्तरम् अजाद्यतष्टाप् इति विधिसूत्रस्य विवरणस्य आरम्भं कृतवन्तः। तत्र अजादिगणः अस्ति इति अस्माभिः दृष्टम्। अजादिगणस्य तत्र अहं विवरणमपि तत्र दत्तवान्। अजादिगणः दर्शितः। गणपाठस्य प्रयोजनं किम् इत्यपि प्रतिपादितं मया। गणपाठविषये इतोपि तत्र सूत्रविवरणे अग्रे प्रतिपाद्यते। तर्हि तावद्वयं ह्यः अस्माकं चर्चाविषयः आसीत्। अत्र अजाद्यतष्टाप् इत्यत्र अजादिभिः अजादीनाम् अकारान्तस्य च वाच्यं यत् स्त्रीत्वं तत्र द्योत्ये टाप् स्यात् इति तत्र विवरणं दत्तं। स्त्रीत्वं द्योतयितुम् अजादिगणेभ्यः शब्देभ्यः अकारान्त शब्देभ्यः टाप् प्रत्ययः भवति इति काशिका। काशिकायां पञ्चमी विभक्ति अस्ति। सिद्धान्तकौमुद्याः वृत्तौ षष्ठी अस्ति। अत्र अजादीनाम् अकारान्तस्य च वाच्यं यत् स्त्रीत्वं तत्र द्योत्ये टाप् स्यात् इति षष्ठी विवरणमस्ति। अत्र उपरि दिग्योगपञ्चमी अस्ति। दिग्योगे पञ्चमी इति पञ्चमी विभक्ति अस्ति उपरि। तत्र कश्चन भेदः अजाद्यतष्टाप् इत्यस्य विवरणे दृश्यते। काशिकायां पञ्चमी विभक्ति अस्ति। सिद्धान्तकौमुद्यां षष्ठी बहुवचनम् अस्ति। तत्र अजादीनाम् अकारान्तस्य च यत् स्त्रीत्वं वाच्यं तत्र तथा दृश्यते। तर्हि तेन कश्चन लाभः अस्ति इति एवं प्रतिपादयति। तदर्थमेव तत्र एकं वाक्यम् इतोपि सिद्धान्तकौमुद्यां तत्र दत्तमस्ति। वैयाकरणसिद्धान्तकौमुद्याम् अजाद्युक्तिः तु ङीषः ङीपश्च बाधनार्थः इति एतस्मिन् विषये अहं विवरणं कृतवान् अस्मि। तद् ह्यः उक्तवान् अहं ङीप् अनन्तरं ङीष् वयसि प्रथमे पुंयोगादाख्यायां। तस्मिन् विषये इतोपि अहम् अग्रे विवरणं करिष्यामि। तर्हि तत्र एवं तस्य विवरणम् अस्ति। तदनन्तरम् अहम् अजा इति शब्दस्य व्युत्पत्तिमपि दर्शितवान्। अजा इति शब्दस्य व्युत्पत्तिः अपि अभवत्। तद् अजा इति कस्मिन् अर्थे? अजा इति अजादिगणपठितशब्दस्य एकम् उदाहरणं। तत्र अज शब्दस्य तदर्थं दत्तम्। पूर्वोक्त अजाद्युक्तिः ङीषः ङीपश्च बाधनार्थः इति विषये अग्रे प्रतिपादयिष्यामि। तर्हि अत्र अजा इति शब्दः विवृतः मया। अतः इति अस्ति। अकारान्तशब्दानाम् अपि एवं भवति इति अस्ति। अर्थात् अकारान्तस्य च स्त्रीत्वं वाच्यं। यत्र अकारान्तशब्दस्यापि स्त्रीत्वं यत्र वाच्यं भवति तत्र स्त्रीत्वं वाच्यं भवति। अकारान्तशब्दस्य स्त्रीत्वं वाच्यं भवति। अर्थात् तत्र विशेषणं भवति। अर्थात्
तत्र किमस्ति षष्ट्यन्तं यदा करोति तर्हि अकारादि अजादीनाम् अकारान्तस्य च वाच्यं स्त्रीत्वं तत्र द्योत्ये टाप् स्यात् इति तत्र विवरणमस्ति। इत्युक्ते स्त्रीत्वस्य विशेषणं करोति अजादि अजादीनाम् अकारान्तस्य स्त्रीत्वं वाच्यं यदा स्त्रीत्वं तत्र वाच्यं भवति इत्युक्ते तत्र विशेषणं भवति तर्हि तस्मिन् सन्दर्भे इति अस्ति। अजाद्युक्तिः ङीपः ङीषः बाधनार्थः तस्मिन् विषये विवरणं करिष्यामि। तर्हि तत्र द्वितीयविभागः अस्ति अकारान्तस्य इति। तस्य कृते एकम् उदाहरणं तत्र दत्तमस्ति। घट्वा इति उदाहरणं दत्तमस्ति। तत्र घट्वा इति उदाहरणं घट्वा इत्यस्य अकारान्तशब्दस्य उदाहरणं तत्र अस्ति। किमर्थं तत्र घट्वा इति अकारान्त प्रातिपदिकस्य पूर्वमुक्तम् अज इति अकारान्त एव अस्ति परन्तु तद् गणपठितशब्दः इति तद् उदाहरणं तत्र दत्तं। तस्य लाभः पूर्वमुक्तम् अस्माभिः अजाद्युक्तिः तु ङीपः ङीषः च बाधनार्थः इति तस्य इतोपि पुनः विवरणम् अग्रिमपङ्क्तौ भविष्यति। तर्हि अकारान्तस्य इत्यस्य उदाहरणार्थं घट्वा इति शब्दः तत्र दत्तः अस्ति। घट्वा इति किं मञ्चः इत्यर्थः न घट्वा इत्युक्ते मञ्चः इति अस्ति। वस्तुतः व्याकरणशास्त्रे एवं संस्कृते तु एवं भवति। तत्र कथमस्ति तत्र एवं तत्र किं वदामः वयम् एवं घट्वा इति नपुंसकलिङ्गमस्ति तेन कारणेन तत्र नपुंसकलिङ्गे प्रयोगः इत्यादि विषयाः अत्र नास्ति। अत्र तु सर्वेषां शब्दानां लिङ्गव्यवस्था तु अस्ति एव। तत्र एवमस्ति घट घट धातु अस्ति। घट घट इति धातोः निष्पन्नः शब्दः एषः। धातु निष्पन्नः शब्दः घटकाङ्क्षायाम् इति अस्ति। घटकाङ्क्षायाम् इति धातु निष्पन्नः शब्दः तत्र अश पृषि लेटि काणि घटि विशिभ्यः क्वन् इति उणादिसूत्रमस्ति। तेन उणादिसूत्रेण यदा उणादिसूत्राणाम् अध्ययनं वयं कुर्मः तस्मिन् सन्दर्भे एतस्मिन् विषये अधिकं पठामः। तत्र सूत्रं किमस्ति आश पृषि लटि काणि खटि विशिभ्यः क्वन् इति अस्ति। भवन्तः अनन्तरं उणादिसूत्रं द्रष्टुं शक्नुवन्ति। आश पृ इति स्मरणं स्थापयतु। तर्हि एतेन सूत्रेण तत्र क्वन् इति प्रत्ययः भवति। क्वन् प्रत्यये वकारः अवशिष्यते। तर्हि घट्ट घट्ट इति प्लस् व घट्वा इति शब्दः निष्पन्नः भवति। घट्वा इति शब्दः निष्पन्नः भवति। तत् प्रातिपदिकं भवति। तस्मात् घट्वा इति प्रातिपदिकात् तत्र पुनः किं भवति तत्र घट्वा प्रातिपदिकात् अकारान्त शब्दः अस्ति इति कृत्वा तत्र टाप् प्रत्ययः भवति इति तस्य विवरणम् अस्ति। तत्र पश्यामः वयं यदा यदा किमस्ति पश्यतु एवमस्ति। घट्ट घट्ट इति भवति। तत्र घट इति हलन्तशब्दः भवति। धातुः भवति घट् इति। तस्मात् कः प्रत्ययः नैरे वन् प्रत्ययः भवति। उणादिप्रत्ययः एषः। उणादिप्रत्ययः एषः। तत्र अनुबन्धलोपः भवति चेत् तत्र किं भवति एवं भवति। आम् घट्वा घट्वा इति भवति। इति प्रातिपदिकं भवति। उणा अव्युत्पन्नप्रातिपदिकम् अस्ति। अहं केवलं कौतुकार्थम् उक्तवान्। अव्युत्पन्नप्रातिपदिकम् अस्ति। एतद् व्युत्पन्नप्रातिपदिके यदा भवन्तः जानन्ति खलु यदा उणादिसूत्रैः ये शब्दाः निष्पादिताः भवन्ति ते सामान्यतः अव्युत्पन्नशब्दानां केटेगरी मध्ये एव भवन्ति। परन्तु केवलं कौतुकार्थम् उक्तवान् तावदेव। तत्र
तत्र खट्वा इति भवति। तर्हि अयं शब्दः अकारान्तशब्दः, अयं शब्दः अकारान्तशब्दः। अकारान्तशब्दस्य उदाहरणम् अतः इति अस्ति खलु, अजाद्यतः। तर्हि अजादिगणस्य अज इति उदाहरणम्, अतः इत्यस्य एतत् उदाहरणं, तस्मात् टाप् इति भवति। तर्हि एवं तावदेव तत्र खट्वा इति भवति, आ भवति, तर्हि मिलित्वा किं भवति, खट्वा इति भवति। सवर्णदीर्घः घात्वा इति किमर्थं भवति? तत्र मुद्रणे कंप्यूटर किमपि स्थापयति, स्वयं करोति। खट्वा इति भवति, सवर्णदीर्घः खट्वा इति भवति। अद्य अहं दोषं न करिष्यामि, अद्य अहं निश्चयेन हल्ङ्याभ्यो दीर्घासुद्धिस्य पृक्तं हल् इति सूत्रेण लोपं करिष्यामि, चिन्ता न करणीया। सम्यक् अभवत् न? ससजुषुरुः इति न उक्तवान् अद्य। अस्तु, खट्वा इति तस्य एवं रूपं भवति, रैट्? मम ध्वनिः श्रूयते वा न वा? हाँ, श्रूयते। श्रूयते वा? आम्। रैट् रैट्। परन्तु भवतां सर्वेषां चित्राणि निश्चलानि दृश्यन्ते अत्र। इत्युक्ते मम तत्र एतत् किञ्चित् मम नेट् समस्या वर्तते। नेट् समस्या अस्ति इति मन्ये। भवन्तः सर्वे स्टिल् फोटोस् दृश्यन्ते, कोऽपि कस्यापि मुखं न चलति। येषां मुखानि दृश्यन्ते, मुखदर्शकाः ये सन्ति ते निश्चलाः दृश्यन्ते अत्र। एकक्षणम्, अहं मम इंटरनेट कनेक्शन किञ्चित् शिफ्ट करोमि, एक स्विच ओवर करिष्यामि, एकक्षणम्। इदानीं दृश्यते, इदानीं किञ्चित् चलनात्मकं दृश्यते। रैट्, शिवराममहोदयः अपि आगतः। रैट्, पूर्वं कस्यापि तत्र अन्धकारः दृश्यते स्म। रैट्, अस्तु, योग्यं, गुड्। तर्हि इदानीं एषः विषयः प्रतिपादितः मया। सो अयं विषयः समाप्तः, घट्वा इति विवरणम् अभवत्। तर्हि वयम् अग्रे गच्छामः। इदानीम् एतत् उदाहरणद्वयम्, अजादिगणस्य एकम् उदाहरणं दर्शितम्, अनन्तरम् अकारान्तशब्दस्य एकम् उदाहरणं दर्शितम् इति एवम् उदाहरणद्वयं। तदेव अजा इति अस्ति। अतः, अतः इत्युक्ते तत्र अतः इत्युक्ते तस्य कृते एतदुक्तम्, अतः इति अकारान्तशब्दानाम् उदाहरणम् इति। अजादिभिः स्त्रीत्वस्य विशेषणात् न इह, तदेव अहम् उक्तवान् पूर्वम्। अत्र काशिकायाम् अनन्तरं वृत्तौ भेदः अस्ति इति। काशिकायां पञ्चमी अस्ति, अत्र वृत्तौ तु षष्ठी अस्ति। तर्हि अत्र अजादिभिः स्त्रीत्वस्य विशेषणात्, अजादिगणपठितशब्दैः अथवा तत्र स्त्रीत्वस्य विशेषणात्, स्त्रीत्वस्य विशेषणं करोति। अर्थात् किं भवति, विशेषणं स्त्रीत्वस्य विशेषणम् अस्ति अजादि, स्त्रीत्वं वाच्यं भवति। स्त्रीत्वं वाच्यं यत्र भवति, अजादि विशेषणमस्ति, अजादीनां यत्र स्त्रीत्वं विशेषणं भवति, तस्मात् कुत्र भवति, यत्र समासः भवति तत्र समासे तु अयं विषयः न भवति। अत्र वैयक्तिकं तत्र शब्दानामेव भवति। यत्र समासार्थः भवति तत्र तु अयं प्रत्ययः न भवति इति एतस्य लाभः। अजादिभिः स्त्रीत्वस्य विशेषणं करोति इति कारणेन। इत्युक्ते षष्ठी विभक्तौ विवरणस्य तत् सः लाभः इति सिद्धान्तकौमुदीकारस्य मतं। दिग्योगे पञ्चमी इति भवन्तः पश्यन्तु, तत् पुनरपि एकवारम् अहं दर्शयामि। तत्र पश्यतु, सिद्धान्तकौमुद्याम् अजादीनाम् अकारान्तस्य च वाच्यं यस्त्रीत्वं तत्र विशेषणमस्ति।
स्त्रीत्वस्य अजादीनाम् अकारान्तस्य इति विशेषणमस्ति। स्त्रीत्वं वाच्यं भवति, तत्र स्त्रीत्वं वाच्यं भवति, तत्र विशेषणं भवति अजादीनाम् अकारान्तस्य इति। परन्तु यदा वयं कौमुद्य काशिकायां वयं गच्छामः, तत्र दिग्योगे पञ्चमी इति पञ्चमी अस्ति, तत्र प्लेन् अर्थः कथम् अजादिगणपठितशब्देभ्यः अकारान्तशब्देभ्यः टापु प्रत्ययः भवति इति अस्ति। तर्हि अत्र पश्यतु, पञ्चमी एकवचनमस्ति, तेन तेन किं भवति, अनेन सूत्रेण टाप् टाप् तत्र तावदेव अस्ति। तर्हि एषः एतस्य लाभः कः इत्युक्ते, एतस्य लाभः आचार्यः कथयति अत्र। एतेन किम् अस्ति, एतेन एकक्षणम् अत्र पश्यतु, विशेषणात् पञ्चाजी इति एकम् उदाहरणमस्ति। पञ्चाजी इति एकं प्रत्युदाहरणं। पञ्चाजी प्रत्युदाहरणं तत्र तस्य कः अर्थः अस्ति, तत्र पञ्चानाम् अजानां समाहारः, पञ्चानाम् अजानां समाहारः इति किमस्ति, पञ्चाजी इति शब्दः। तत्र भवन्तः जानन्ति, वयं तद्धितप्रकरणं पठितवन्तः। तद्धितार्थ उत्तरपद समाहारे च, तद्धितार्थ उत्तरपद समाहारे च इति सूत्रेण तत्र समासः भवति। पञ्चानाम् अजानां समाहारः इति पञ्चाज शब्दः भवति। पञ्चानाम् अजानां समाहारः भवति, तत्र किं भवति, द्विगु अस्ति, तर्हि तेन कारणेन द्विगुश्च इति सूत्रेण तत्र द्विगुसंज्ञा भवति। द्विगुसंज्ञा भवति चेत् तत्र तत्र वार्तिकमस्ति, अकारान्तोत्तरपद द्विगुः स्त्रियाम् इष्टः इति वार्तिकं भवन्तः स्मरन्तु। अहमेव पाठितवान् इति स्मरामि, सिद्धान्तकौमुद्यां। भवन्तः स्मरन्ति वा इति न जानामि। अकारान्त उत्तरपदात् द्विगुः स्त्रियाम् इष्टः इति आधारेण, वार्तिक आधारेण तत्र किं भवति, ङीप् प्रत्ययः भवति। ङीप् प्रत्ययः भवति। ङीप् प्रत्ययस्य प्रक्रिया वयम् अनन्तरं पश्यामः, तद् यदा अग्रे भवति तदा वयं पश्यामः। ङीप् प्रत्ययः भवति चेत् पञ्चाजी इति भवति। पञ्चाजी इति शब्दः भवति। तत्र किमस्ति, तत्र पञ्चाजी शब्दात् किं भवति, स्त्रीत्वं, स्त्रीत्वस्य प्रतीतिः भवति, न तु अज शब्दात्, न तु अज शब्दात्। तत्र समाहारार्थक पञ्चाजी इति शब्दात् स्त्रीत्वस्य विवक्षा भवति, न तु केवलम् अज शब्दात्। तेन कारणेन तत्र किं न भवति, तत्र टाप् न भवति, तत्र ङीप् भवति इति तत्र आचार्यस्य तत्र विवरणमस्ति। पञ्चाजी इति रूपं भवति। तर्हि पञ्चाजी शब्दात् स्त्रीत्वार्थस्य प्रतीतिः भवति। तेन कारणेन द्विगुसमासः तत्र भवति, समाहारार्थः तत्र अस्ति। समाहारार्थे स्त्रीत्वस्य प्रतीतिः भवति, समाहारात् स्त्रीत्वस्य प्रतीतिः भवति। तेन कारणेन तत्र किं भवति, ङीप् भवति। अजशब्दात् तत्र स्त्रीत्वस्य प्रतीतिः नास्ति। तेन कारणेन तत्र टाप् नास्ति इति एकं विवरणं तत्र दत्तमस्ति। तदेव पञ्चाजी इति शब्दः तत्र दत्तः अस्ति। पञ्चाजी इति शब्दः पञ्चाज शब्दः। पञ्चाज शब्दात् ङीप् प्रत्ययः भवति चेत् ङीप् प्रत्ययस्य यदा प्रक्रिया भवति तदा वयं पश्यामः। तत्र द्विगोः इति ङीप्, तत्र सूत्रमपि दत्तमस्ति। द्विगोः इति सूत्रम् अग्रे वयं पठामः एतस्मिन् प्रकरणे। तस्मिन् प्रकरणे द्विगोः यदि सूत्रं भवति तस्मिन् सन्दर्भे अहम् एतस्य विवरणं करिष्यामि। द्विगोः इति सूत्रम् अग्रे भविष्यति, यदा वयम् अग्रे पठामः तदा वयम् एतत् सूत्रं द्रष्टुं शक्नुमः। इदानीमेव तस्य वक्तव्यम् इति नास्ति। तद् 4-5 कदा अस्ति, कुत्र अस्ति, 4-7-9 मध्ये अस्ति। किञ्चित् 20 सूत्रानन्तरं तदायाति। अत्र हि समासार्थ समाहारनिष्ठं स्त्रीत्वम् इति उक्तं। तदेव अहम् इदानीं विवृतवान्। तर्हि तद्विवरणम् इदानीं तावत् पर्याप्तम् इति मन्ये। द्विगोः इति ङीप्, अत्र हि समासार्थ समाहारनिष्ठं स्त्रीत्वं। तत्र स्त्रीत्वं समाहारनिष्ठमस्ति, न तु अज इति शब्दात्। तत्र पूर्णसमासात् स्त्रीत्वस्य विवक्षा अस्ति, न तु केवलम् अज शब्दात् इति तस्य आशयः।
इदानीम् एकं लघुविवरणम् अग्रे ददाति। अजा, एडका, अश्वा, चटका, मूषिका एते सर्वे जातिवाचकाः। एते शब्दाः जातिवाचकाः शब्दाः भवन्ति। तत्र किमस्ति, एतेभ्यः शब्देभ्यः यदा अज इति उदाहरणं तु वयं दृष्टवन्तः। तर्हि अत्र अजा, एडका, एडका इत्युक्ते कः? एडका अपि एवमेवम् अस्ति। एडका इति एवम् एवं किं वदामः, एडका इत्यस्य अजविशेषः, अजविशेषः एडका। अश्वा, चटका, मूषिका एतेभ्यः शब्देभ्यः इदानीं प्रश्नः एषः, भवन्तः अकारान्तशब्दानां टापु प्रत्ययः विहितः अस्ति। अजाद्यतष्टाप् इत्यत्र अकार अजादीनाम् अनन्तरम् अकारान्तशब्दानामपि नीप् टापु प्रत्ययः विहितः अस्ति। तर्हि एते सर्वे शब्दाः के शब्दाः? अज, एडक, अश्व, चटक, मूषिक एते सर्वे शब्दाः अकारान्तशब्दाः, राइट? अकारान्तशब्दाः। तर्हि स्वयमेव एते शब्दाः अकारान्तशब्दाः इति कारणेन स्वयमेव तत्र टापु प्रत्ययः भवत्येव। तर्हि पुनः गणे निर्देशः व्यर्थः, तस्य का आवश्यकता इति प्रश्नः। तत्र अजादिगणे एतेषां शब्दानां प्रयोगः किमर्थम् इति प्रश्नः। किमर्थं प्रश्नः आगतः? कारणम् एते सर्वे शब्दाः अपि अकारान्तशब्दाः। अज, एडक, अश्व, चटक, मूषिका एते सर्वे शब्दाः अकारान्तशब्दाः। तर्हि पुनः गणे पठनेन कः लाभः? अन्यथापि अजाद्यतष्टाप् अतः इति अकारान्त शब्दानां तत्र टापु भवति एव। तस्य उत्तरं वदति, तत्र एते सर्वे शब्दाः जातिलक्षण शब्दाः भवन्ति। अत्र अज, एडक, अश्व, चटक, मूषिक इति एते सर्वे शब्दाः जातिलक्षण शब्दाः भवन्ति। तर्हि जातिलक्षण शब्दाः भवन्ति इति कृत्वा तत्र किं भवितुम् अर्हति? जातेरस्त्री विषयात् इति तत्र नीपु प्रत्ययः भवितुम् अर्हति। जातेरस्त्री विषयात् इति तत्र सूत्रमस्ति अग्रे, तद् वयम् अग्रे पठामः। तत्र अग्रे तत् सूत्रम् आयाति। तेन जातेरस्त्री विषयात् इति सूत्रेण तत्र किं न भवेत् इति कृत्वा तत्र नीपु प्रत्ययः न भवेत्, तस्य बाधा भवेत्। तदर्थं नीष् प्रत्ययः न भवेत्, तस्य बाधा भवेत् इति कृत्वा तत्र किमस्ति? एते शब्दाः गणे पठिताः। एते शब्दाः गणे पठिताः नीष् प्रत्यय बाधनाय इत्यर्थः। कस्य? कीदृश? जातिलक्षण नीष् प्रत्यय बाधनाय। जातेरस्त्री विषयादयो जातेरस्त्री विषयात् इति अग्रे तं सूत्रं वयं पठामः। तर्हि तेन सूत्रेण नीष् भवितुमर्हति, तस्य बाधनाय। तदेव वयम् अत्र उक्तवन्तः। प्रथमं पश्यतु, अजाद्युक्तिः नीशः नीपश्च बाधनाय इति। पूर्वमपि अस्माभिः एषः विषयः चर्चितः। अजाद्युक्तिः तु किमर्थं? नीशः नीपश्च बाधनाय इति उक्तमस्ति। तर्हि अज, एडक, अश्व, चटक, मूषिका येषु जातिलक्षण नीष् प्राप्तः, तस्य बाधनाय अत्र गणे एतेषां शब्दानाम् उच्चारणम् इति उक्तम्। द्वितीयं, बाला, वत्सा, होठा, मन्दा, विलाता इति एते शब्दाः भवन्ति। बाला, बाला, वत्सा, बच्ची, तत्सर्वं तत्र अपरः शब्दः अस्ति होठा। होठा इति शब्दः अस्ति। होठा इत्यस्य तत्र कः अर्थः? होडा इत्युक्ते कुमारी इत्यर्थः। होडा इत्युक्ते कुमारी इत्यर्थः। शब्दं श्रुत्वा किञ्चित् सुन्दरः शब्दः नास्ति, परन्तु होडा इत्युक्ते कुमारी इत्यर्थः अस्ति। मन्दा, मन्दा इत्युक्ते मन्दा अपि कुमारी अस्ति।
मन्दा मन्दा अस्ति कुमारी इत्यर्थः अस्ति मन्दा भवति विलाता विलाता इति शब्दः अस्ति विलाता इति शब्दः कुमारी एते सर्वे कुमारी इत्यर्थे प्रयुज्यते एते सर्वे शब्दाः तत्र एतद् किमर्थम् अहम् अर्थम् उक्तवान् इत्युक्ते तस्य आवश्यकता अस्ति किमर्थम् एतत् सर्वं वयोवाची शब्दाः एते सर्वे शब्दाः वयोवाची शब्दाः तेन कारणेन अत्रापि प्रश्नः एषः किं बाल वत्स होड मन्द विलात अकारान्त शब्दाः तर्हि अतः इति अकारान्तत्वादेव तत्र टाप् प्राप्ते सति पुनः गणे किमर्थं प्रवेशः एतेषां शब्दानाम् इति प्रश्नः तस्य उत्तरमस्ति एते सर्वे शब्दाः वयोवाचिनः शब्दाः कौमारं दर्शयति कुमारवाची तर्हि तत्र यत्र वयोवाची भवति प्रथमवयोवाचिभ्यः शब्देभ्यः नीपु प्रत्ययः भवति वयसि प्रथमे इति 478 सूत्रमस्ति अग्रे पठामः वयम् एतस्मिन्नेव प्रकरणे अस्ति अग्रे पठामः वयसि प्रथमे इति सूत्रेण एतेभ्यः शब्देभ्यः नीपु प्रत्ययः भवितुम् अर्हति कारणम् एते सर्वे शब्दाः वयोवाचिनः शब्दाः इति कृत्वा यदा वयोवाची शब्देभ्यः वयसि प्रथमे इति सूत्रेण तत्र नीपु प्रत्ययः भवितुम् अर्हति नीपु प्रत्ययः भवति चेत् तत्र किं भवति बाला इति रूपं न भवति बाली इति रूपं भवति वत्सा इति रूपं न भवति वत्सी इति रूपं भवितुम् अर्हति परन्तु ते तादृशरूपाणि अनिष्टरूपाणि तथा प्रयोगः नास्ति अहं ह्यः अपि उक्तवान् मराठी भाषायां सामान्यतः हिंदी प्रदेशेषु च बाली इति रूपं दृश्यते स्त्रीलिङ्गे भवन्तः नाम स्थापयन्ति गृहेषु गृहनाम स्थापयन्ति बाली इति कदाचित् अत्र उपस्थितेषु बाली स्यात् परन्तु यदा वस्तुतः संस्कृते तथा बाली इति शब्दः पुल्लिङ्गे भवति बाली अस्ति संस्कृते परन्तु सः तु वानरश्रेष्ठः बाली अस्ति तत्तु सा बाली इति शब्दः अत्र न योज्यः महिलाः बालकाः वानरमुखाः इति वदन्ति चेत् ते मां मारयन्ति तर्हि बाला इति तत्र बाला शब्दस्य स्त्रीलिङ्गे एव बाली इति अहं स्वीकृतवान् सदा प्रयोगः नास्ति अस्तु नाम तत्र पश्यतु तत्र एतेन कारणेन यदा उदाहरणाय भवन्तः जानन्ति कुमारशब्दः पश्यतु कुमारशब्दस्य स्त्रीत्वविवक्षायां किं रूपं भवति कुमारी इति भवति कुमारी इति रूपं भवति कथं भवति वयसि प्रथमे इति सूत्रेण भवति नीपु प्रत्ययः भवति नीपु प्रत्ययः भूत्वा तत्र किं भवति कुमारी इति शब्दः भवति इदानीं पश्यतु एतस्य विवरणम् अत्र पूर्णं समाप्तं कस्य विवरणम् अजाद्युक्तिः नीशः नीपश्च बाधनाय इति यदुक्तं तस्यैव विवरणम् अत्र दत्तम् अजा एडका अश्वा चटका मूषिका येषु जातिलक्षण नीषु प्राप्तः तस्य बाधनाय द्वितीयं बाला वत्सा होढा मन्दा विलाता येषु वयसि प्रथमे इति ङीप् प्राप्तः तस्य बाधनाय इति एतेषां शब्दानां गणे सन्निवेशः इति एतस्य विवरणं तावदेव एतस्य विवरणमस्ति तावद् विवरणं कृत्वा वयम् अग्रे गच्छामः इदानीम् एतावदेव तस्य विवरणमस्ति तदनन्तरं नेक्स्ट एतावत्पर्यन्तं भवन्तः अवगतवन्तः इति मन्ये अग्रे अग्रे इतोपि सरलता भवति कारणं कस्यापि प्रकरणस्य आरम्भदशायां किञ्चित् काठिन्यं वर्तेत कारणं किञ्चित् नवीनं प्रकरणं भवति अस्मिन् प्रकरणे अग्रिमम् अस्ति एकं वार्तिकम् अस्ति किं वार्तिकम् अस्ति इति पठामः सम्भस्त्राजिनशनपिण्डेभ्यः फलात् इति वार्तिकम् किं वार्तिकमस्ति सम्भस्त्राजिनशनपिण्डेभ्यः फलात् इति वार्तिकम्
एतद् वार्तिकमस्ति तत्र वार्तिकमत्रापि अस्ति तत्र पश्यतु अहम् एतद् दर्शितवान् किमर्थम् इत्युक्ते तत्र वार्तिकस्य विवरणं किञ्चित् दत्तमस्ति सिद्धान्तकौमुद्यां तु केवलं वार्तिकमेव उक्तमस्ति भवन्तः अत्र पठितुं शक्नुवन्ति स्क्रीन् सम्भस्त्राजिन शणपिण्डेभ्यः फलात् इति अनेन वार्तिकेन किं भवति तत्र फलशब्दः केभ्यः समपूर्वकफलशब्दः भस्त्रपूर्वकफलशब्दः अजिनपूर्वकफलशब्दः क्षणपूर्वकफलशब्दः पिण्डपूर्वकफलशब्दः एवं संफल भस्त्रफल अजिनफल क्षणफल पिण्डफल एतेभ्यः टाप् प्रत्ययः भवति इति सूत्रार्थः वार्तिकस्य अर्थः स्पष्टः टाप् प्रत्यय विधायकं वार्तिकं टाप् प्रत्यय विधायकं वार्तिकं केभ्यः शब्देभ्यः संफल भस्त्रफल अजिनफल क्षणफल पिण्डफल एतेभ्यः टाप् प्रत्ययः भवति इति तस्य वार्तिकस्य अर्थः समृद्धानि फलानि यस्याः सा इत्यर्थे संफला इति शब्दः कः शब्दः संफल शब्दः यदा समृद्धानि फलानि यस्याः सा काचित् लता एवं लतासु अपि फलानि भवन्ति तर्हि यदा पैशन फ्रूट इत्यादिकं भवति तद् लतायां भवन्ति तर्हि यथेष्टं फलानि भवन्ति तादृशी लता तर्हि किं भवति संफला इत्युच्यते समृद्धानि फलानि यस्याः सा इति संफल शब्दात् कः प्रत्ययः स्त्रीत्व विवक्षायां टप् इदानीम् अभवत् इदानीम् एतस्य प्रक्रिया मम किञ्चित् अधिक करणीयं नास्ति संफल यन्त्रः मोनुस्वारः वा अनुस्वारस्य इ परसवर्णः इत्यादिकं यन्त्रस्य ज्ञानं नास्ति तेन समस्या भवति एवं करणीयं भवति संफल इति भवति यदि यन्त्रं करोति चेत् अनुस्वारं करोति संफल इति टैप् करोति चेत् तत्र संफल इति भवति तस्मात् कः प्रत्ययः टाप् प्रत्यय अनुबन्धलोपे आ इति अवशिष्यते सवर्णदीर्घः अभवत् सुप्रत्ययस्य हल्ङ्याभ्यो दीर्घात् सुधिस्य पृक्तं हल इति लोपः इदानीम् अहं न लिखामि तत्र केवलं सुप्रत्ययः अस्ति केवलं सुप्रत्ययस्य लोपः एतत् सर्वत्र भवति यदा ऊङति इति यदा आगच्छति तत्रैव वयं ससजुषोरुः अनन्तरं ऋत्वविसर्गं कुर्मः तावत् पर्यन्तं ङीप् ङीष ङीन टाप् डाप् चाप् सुप्रत्ययस्य हल्ङ्याभ्यो दीर्घात् सुधिस्य पृक्तं हल इति प्रथमा एकवचने लोपः भवति तेन कारणेन एतद् भवन्तः अंडर्लाइन कृत्वा स्थापयन्तु अहं वारं वारम् इतः परम् एतस्मिन् विषये विवरणं न करिष्यामि भवन्तः इदानीम् अवगच्छन्तु अग्रिमं किमस्ति अग्रिमशब्दः कः भस्त्रफला भस्त्र इत्युक्ते किमस्ति भस्त्र इति वयं पूर्वमेव उक्तवन्तः न भस्त्र इति वयं कुत्रचित् प्रकरणे शब्दः आगतः कृतन्तप्रकरणे वा तद्धितप्रकरणे वा इति न जानामि तत्र किमस्ति यदा जलं स्थापयितुं किं वदति चर्मणा निर्मित पात्रविशेषः यदा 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 मरुप्रदेशेषु सर्वं जनाः एवं गच्छन्ति तर्हि जलं नयितुं भस्त्र इति घटाकारः कश्चन चर्मनिर्मित पात्रविशेषः भस्त्र इव फलानि
भस्त्र इव फलानि यस्याः सा भस्त्रफला इति तस्य विग्रहवाक्यम् एवमस्ति। भस्त्रफला इत्यस्य किमस्ति? भस्त्र इव फलानि भस्त्रा इव फलानि यस्याः सा लता इति विग्रहे भस्त्रफला इति अस्ति। तत्र वस्तुतः किमस्ति? किं रूपमस्ति तत्र? भस्त्रफला। तत्र मूलतः वस्तुतः स शब्दः भस्त्रा इति अस्ति। मूलतः स शब्दः भस्त्रा इति अस्ति। वस्तुतः भवतः विषयः नास्ति अत्र केवलं वयं भस्त्रफल इति शब्दादेव प्रत्ययं कुर्मः। तथापि भवतां ज्ञानाय वदामि, मूलतः सः शब्दः भस्त्रा इति आकारान्तशब्दः अस्ति, परन्तु यदा समासः भवति तत्र तस्य ह्रस्वः भवति। ज्ञापोः संज्ञाछन्दसोः इति तत्र सूत्रमस्ति। किं सूत्रमस्ति? ज्ञापोः संज्ञाछन्दसोः ज्ञापोः संज्ञाछन्दसोः इति सूत्रमस्ति। ज्ञापोः संज्ञाछन्दसोः इति सूत्रेण तत्र ह्रस्वः भवति। तेन भस्त्रफल इति भवति। अन्यथा कथं भवति इत्युक्ते अन्यथा एवं भवति। पश्यतु, भस्त्रा इति अस्ति, अनन्तरं फल इति अस्ति, एवमस्ति। तर्हि तत्र तस्य आकारस्य ह्रस्वः भूत्वा भस्त्रफल इति भवति। भस्त्रफल इति भवति। एवं तस्य प्रयोगः भवति, भस्त्रफल इति। तस्मात् सुप्रत्ययस्य लोपे तत्र किं भवति? भस्त्रफल इति भवति। नेक्स्ट अग्रिमं किमस्ति? अजिनफल इति अस्ति खलु? अजिनफल इति अजिनं चर्मणा निर्मितं पात्रमस्ति। अजिनम् इत्युक्ते चर्मणा निर्मितं पात्रम्। अजिनफल, अजिनफल इति समानार्थः। अजिनम् इव फलं यस्याः सा। अजिनम् इव फलं यस्याः सा इति अजिनफल शब्दः। तस्मादपि टाप् प्रत्ययः भवति। अजिनफला इति रूपं भवति। पुनः के शब्दाः भवन्ति? क्षणफला इति एकः शब्दः अस्ति। पिण्डफला इति अपरः शब्दः अस्ति। क्षणफला इति शब्दः, पिण्डफला इति शब्दः अस्ति। तत्र एवं पूर्वोक्तप्रकारेण अयं शब्दः, एतौ द्वौ शब्दौ अपि वस्तुतः वैद्यकीय शब्दः, औषधविशेषः। अत्र कोऽपि वैद्यः उपविष्टः अस्ति चेत् ते वक्तुं शक्नुवन्ति किमस्ति इति। अहं न जानामि। तत्र उभयमपि औषधविशेषः अस्ति। क्षणफल अनन्तरं पिण्डफल, एतद्द्वयमपि औषधविशेषः अस्ति। तत् कस्यचित् औषधि नाम अस्ति। तर्हि पिण्डफल इत्युच्यते, क्षणफल इति उच्यते। अहं न जानामि। केरलेषु तत्र आयुर्वेद तत्र एक तैलमस्ति, पिण्डतैलम् इत्युच्यते। तद् पिण्डतैलम् इत्युच्यते। कदाचित् एतेन निर्मितं स्यात्, अहं न जानामि, केवलं मम कल्पना अस्ति। तद् आयुर्वेद विषग्वराः प्रमाणं तत्र अहं न जानामि तस्मिन् विषये। परन्तु एतत् शब्दद्वयमपि औषधिविशेषः इति जानामि। तर्हि क्षणफल पिण्डफल इति तावदेव एतस्य वार्तिकस्य विवरणमस्ति। नेक्स्ट वार्तिकमस्ति सदच् काण्ड प्रान्त शतैकेभ्यः पुष्पात् इति वार्तिकम्। एतस्मिन् प्रकरणे अग्रिमं वार्तिकं भवन्तः द्रष्टुं शक्नुवन्ति। तत्र एतदुक्तं मया ज्ञापोः ह्रस्वः इति, तत्र भस्त्रफल इति। तदनन्तरं वार्तिकमस्ति एतद् वार्तिकमस्ति सदच् काण्ड प्रान्त शतैकेभ्यः पुष्पात् इति अस्ति। तत्र पश्यतु के शब्दाः सन्ति। तत्र के शब्दाः भवन्ति? सद्, अच्, काण्ड, प्रान्त, शत, एक। एतेभ्यः शब्देभ्यः पुष्पशब्दे भरे पुष्पशब्दस्य समासः भवति। एतेभ्यः शब्देभ्यः
पुष्पशब्दस्य यदा समासः भवति तस्मिन् सन्दर्भे किं भवति तेभ्यः शब्देभ्यः अपि टाप् प्रत्ययः भवति पश्यतु अत्र अनेन वार्तिकेन यदा सत् पुष्प प्राच तत्र अच इति अस्ति खलु अच इति प्रा उपसर्गपूर्वक अच अस्ति तर्हि तत्र प्राच इति अस्ति तत्र प्राच इति अस्ति तस्य लुप्तन अञ्च धातुः अस्ति वस्तुतः तत्र प्राक् पुष्प इति प्राञ्ची इति शब्दः अस्ति प्राञ्च अर्थं वदामि अनन्तरं प्राक् पुष्प काण्डपुष्प प्रान्तपुष्प शतपुष्प एकपुष्प एतेभ्यः शब्देभ्यः टाप् प्रत्ययः भवति इत्यर्थः के शब्दाः पुनरेकवारं सत्पुष्प प्राक्पुष्प काण्डपुष्प प्रान्तपुष्प शतपुष्प एकपुष्प एतेभ्यः शब्देभ्यः टाप् प्रत्ययः भवति तर्हि तत्र किमस्ति तत्र एवं भवन्ति सद्फला सद्फला इत्यस्य विग्रहवाक्यं किं भवति सत्पुष्प इति सत्पुष्प सन्ति पुष्पाणि भवति खलु सत्पुष्प इति भवति तत्र सत्पुष्प इत्युक्ते साधूनि पुष्पाणि यस्याः साधूनि पुष्पाणि यस्याः इति विग्रहे तत्र तत्र किं भवति किं यदा सत्पुष्प इति शब्दः भवति सत्पुष्प इति शब्दः भवति तेन तत्र सत्पुष्पा इति तत्र भवति एवमेवं पूर्वकालिकानि पुष्पाणि यस्याः सा प्राक्पुष्प पूर्वकालिकानि पुष्पाणि यस्याः सा लता इति प्राक्पुष्प इदानीं प्रक्रिया करणीया वा न आवश्यकं खलु प्रक्रियायाः आवश्यकता नास्ति यदा भवन्तः जानन्ति सत्पुष्प टाप् सत्पुष्प आ सत्पुष्प प्राक्पुष्प टाप् प्राक्पुष्प आ प्राक्पुष्प इति काण्डपुष्प इत्यस्य कः अर्थः तत्र एवमस्ति एते शब्दाः अपि केचन लतावाचक शब्दाः मम हस्ते तस्मिन् विषये अधिकविवरणं नास्ति परन्तु एते सर्वे लताः एताः सर्वाः लताः तेन अहम् अधिकं न जानामि तस्मिन् विषये तत्र काण्डपुष्प प्रान्तपुष्प शतपुष्प इति एकपुष्प इति एते सर्वे शब्दाः कुत्रचित् बालमनोरमाकारः वा भवतु तत्त्वबोधिनीकारः वा भवतु तस्मिन् विषये अधिकं विवरणं न दत्तवान् इति कृत्वा अहमपि इदानीं हैण्डिकेप्ड् तेन भवन्तः एव यदा वाचस्पत्यं वा कुत्रचित् शतपुष्प इत्यादि पुष्पाणि सन्ति अहं जानामि शतपुष्प इति प्रयोगः अस्ति तर्हि एवम् एतेभ्यः सर्वेभ्यः शब्देभ्यः टाप् प्रत्ययः भवति तर्हि काण्डपुष्प प्रान्तपुष्प शतपुष्प एकपुष्प इति एतेभ्यः एवं टाप् प्रत्ययः भवति इति अग्रे गच्छामः अग्रिमं वार्तिकं किमस्ति मूलान्नयः इति अस्ति खलु किं शूद्रा च महत्पूर्वा जातिः तदस्ति वा आम् कुत्रचिदेवं रैट् शूद्रा च अमहत्पूर्वा जातिः इति अस्ति शूद्रा च अमहत्पूर्वा शूद्रा च जातिः इति अन्वयः किं भवति अमहत्पूर्वा शूद्रा च जातिः इति अस्ति तत्र अजाद्यदष्टाप् इत्यत्रैव अस्ति शूद्रजातिः वाच्या चेत् वार्तिकस्य अर्थः अत्र दत्तः अस्ति भवन्तः द्रष्टुं शक्नुवन्ति पश्यतु भवताम् अहम् एतत् दर्शयामि कुत्र अस्ति रैट् अजाद्यतः इति प्रकृतसूत्रे पठितं वार्तिकमेतत् वार्तिकस्य अर्थः अत्र अस्ति
शूद्रजातिः वाच्या चेत् अमहत्पूर्वः शूद्रशब्दः स्त्रिया तापं लभते इति जातिलक्षणङीषः अपवादः। तत्र किमस्ति जातिवाचकशब्दः भवति चेत् तत्र टाप् भवति। जातिवाचकः इति तत्र कथं भवति? तत्र शूद्री इत्यपि प्रयोगः अस्ति, शूद्रा इत्यपि प्रयोगः अस्ति। शूद्रात् स्वभार्यायां विधिना ऊढायाम् उत्पन्ना स्त्री शूद्रा। एकः शूद्रः अपरां शूद्रां विवाहं कृतवान्, तस्यां शूद्रायाम् उत्पन्ना स्त्री सा शूद्रा भवति, तस्याः टाप् इति। परन्तु तत्र नियमः अस्ति, तत्र जाति विषयक तत्र जाति विषयक नीष् अपवादः अस्ति एषः। अन्यथा जातेरस्त्री विषयादिति तत्र नीष् प्रत्ययः भवितुम् अर्हति स्म। तस्य अपवादः एतद् वार्तिकम्। परन्तु अत्र कंडीशन् अस्ति, नियमः अस्ति। कः नियमः? अमहत्पूर्वा इति अस्ति। अमहत्पूर्वा इति महत् शब्दः पूर्वं न स्यात्। यदि सा महाशूद्रा अस्ति तर्हि न भवति। महती च सा शूद्रा च इति यदि महाशूद्रा इति भवति चेत् तत्र अयं ताप् प्रत्ययः न भवति, तत्र जातिलक्षण ङीष् भवति, महाशूद्री इति प्रयोगः भवति। तद इति वार्तिकस्य वैशिष्ट्यम्। अमहत्पूर्वा शूद्रा च जातिः इति अस्ति। तदेव शूद्रा च अमहत्पूर्वा जातिः इति वार्तिकम्। वार्तिकस्य अन्वयः अमहत्पूर्वा शूद्रा च जातिः चेत् तदा शूद्रशब्दः स्त्रियां टाप् प्राप्नोति इत्यर्थः। अमहत्पूर्वक शूद्रशब्दात् यदि जातिवाची भवति तर्हि टाप् प्रत्ययः भवति। शूद्र इति शब्दः किमपि तत्र प्रक्रिया दृष्ट्या अधिकचर्चनीयं नास्ति, वयं जानीमः। शूद्रशब्दात् टाप्, तदनन्तरं तत्र किं भवति? शूद्रशब्दात् टाप् भवति चेत् किं भवति? एवमेवं भवति। सवर्णदीर्घः भवति चेत् शूद्रा इति। तस्मात् सुप्रत्यये हलिङ्गाभ्यो दीर्घसिद्धिस्य प्रक्तं हले इति लोपे तत्र शूद्रा इति रूपं भवति इति। शूद्रा च अमहत्पूर्वा जातिः इति। पुंयोगे तु शूद्री भवति। पुंयोगे इति शूद्री इत्युक्ते शूद्रस्य स्त्री इत्यर्थे शूद्री इति भवति। तया शूद्रया भाव्यम् इति नास्ति। यदा मास्टरिन् बाई इव मास्टर् भवति, तस्य पत्नी मास्टरीन् इति उच्यते। मास्टर् भवति, तस्य पत्नी पुंयोगादाख्यायां भवति। तत्र किमर्थम् इत्युक्ते सा तु अनपढ़ स्यात्, सा विद्यालयमेव न दृष्टवती स्यात्, परन्तु तस्य पत्नी अस्ति इति कृत्वा मास्टरीन् बाई इति उच्यते ग्रामेषु। तथा एवमस्ति अत्र। शूद्रस्य स्त्री सा शूद्रा भवेत् इति नियमः नास्ति। तर्हि शूद्रस्य स्त्री इति पुंयोगात् तस्मिन् विषये वयं पठामः। तद् अस्ति अग्रे तद् इण्ट्रेस्टिङ्ग् अस्ति। पुंयोगादाख्यायाम् इति सूत्रं वयं पठामः अग्रे। तद् तस्मिन् सन्दर्भे अहम् एतस्मिन् विषये इतोपि अधिक कामेडी वदामि। अस्तु, अग्रे गच्छामः। शूद्रा च अमहत्पूर्वा जातिः इति अभवत्। पुंयोगे तु शूद्री अमहत्पूर्वा इति किमर्थम् इति प्रश्नः। तत्र अमहत्पूर्वा इति किमर्थम्? प्रत्युदाहरणं। तत्र प्रत्युदाहरणमस्ति। एतत् सर्वं विवृतं मया। पुंयोगे तु शूद्री, अमहत्पूर्वे किं? महाशूद्री इति अस्ति। यदा महशब्दः भवति, यदा काचित् महाशूद्रः, तस्य पत्नी महाशूद्री, तस्य अपत्यं, तर्हि महाशूद्री भवति इति भवति। महाशूद्रा टाप् न भवति, कारणं महशब्दः अस्ति इति कृत्वा। तत्र पश्यतु, तस्य विवरणं मया उक्तं, भवन्तः दृष्टवन्तः स्यात्। पश्यतु, अत्र महती च
सा शूद्रा च इति कर्मधारय समासः। महती च सा शूद्रा च इति कर्मधारय समासः। तत्र किं भवति? पुंवत् कर्मधारय इति पुंवत्वं भवति। तत्र महत्पूर्वशब्दात् टाप् न भवति, किन्तु जातिलक्षण ईशेव भवति। तत्र आभीरी तु महाशूद्री जातिपुंयोगयोः समे इति अमरकोशः अपि प्रमाणरूपेण तत्र दत्तः अस्ति। आभीरी इति उच्यते। आभीरी तु महाशूद्री पुंयोगयोः समे इति। अस्तु नाम तत्र एतावत् पर्याप्तं विवरणम् इति मन्ये। बहु अभवत्। तर्हि तत्र महाशूद्री इति प्रत्युदाहरणं दत्तम्। इदानीं वयम् अत्र पुनः गच्छामः। तत्र महाशूद्री इति अस्ति। केचन अन्ये शब्दाः तत्र दत्ताः सन्ति। तत्र के शब्दाः सन्ति इतोपि तत्र अन्य केचन अजादिगणपठित अन्य केचन शब्दाः कृञ्चा, उष्णिका, देवविशा, ज्येष्ठा, कनिष्ठा इत्यादि शब्दाः तत्र दत्ताः सन्ति। तत्र अजादिगणपठिताः शब्दाः सन्ति। एतेभ्यः किं भवन्ति? एतस्य अण्प्रत्ययान्तप्रयोगः अपि अस्ति। कृञ्चा इति शब्दः, कृञ्चा शब्दस्य अण्प्रत्ययान्तः शब्दः अस्ति। अण्प्रत्ययः भवति चेत् टिट्ठाणन्य इति सूत्रेण ङीष् भवितुम् अर्हति, ङीप् भवितुम् अर्हति। तेन कारणेन तत्र अयं गणे पठितः। यत्क्रौञ्चमिथुनादेकमवधि काममोहितम् इति मानिषादप्रतिष्ठां त्वमगमः शाश्वती समा यत्क्रौञ्चमिथुनादेकमवधि काममोहितम् इति तत्र शब्दः रामायणे अण्प्रत्ययान्तः पठितः अस्ति। अण्प्रत्ययान्तः पठितः अस्ति। यत्क्रौञ्चमिथुनादेकं, कृञ्च इति शब्दात् अण्प्रत्ययः भूत्वा क्रौञ्च इति प्रयोगः अस्ति। तर्हि तत्र एवमस्ति। तेन तदत्र दत्तमस्ति। उष्णिक् शब्दः कश्चन वैदिकः छन्दशब्दः, छन्दोवाची शब्दः उष्णिक् इति शब्दः तत्र अस्ति। गणविशेषे अस्ति देवविशः इति मरुत् अस्ति, तस्य कृते अस्ति सः शब्दः देवविशा इति शब्दः अस्ति। गणविशेषात्मकः शब्दः। एते सर्वे वस्तुतः अदन्तशब्दाः इति भाष्यकारः तस्य भाष्यकारस्य एतेषां शब्दानां गणे पठने उत्साहः नास्ति। भाष्यकारः एतत् तावत् न अङ्गीकरोति। किमर्थम् इत्युक्ते तत्र भाष्यकारस्य मतमस्ति एते सर्वे शब्दाः पचादिगण अन्तर्भूताः शब्दाः। तेन कारणेन पचाद्यच् इति कृत्वा अच् प्रत्ययान्तः शब्दाः अकारान्त शब्दाः भवन्ति। तेन स्वयमेव तत्र टाप् भवति, गणे आवश्यकता नास्ति इति भाष्यकारस्य मतमस्ति। एनिवे वयं सिद्धान्तकौमुदीकारः तत्र दत्तवान् इति कृत्वा तत्र वयम् अग्रे गच्छामः। अथवा पचाद्यच् भवति, अन्यथा कप्रत्ययान्त शब्दः इकुपथ ज्ञा प्रीकिरः कः इति सूत्रमस्ति। इकुपथ ज्ञा प्रीकिरः कः इति कप्रत्ययः अपि भवितुम् अर्हति अत्र। तेन कारणेनापि एते शब्दाः अकारान्त शब्दाः भवितुम् अर्हन्ति। यदि अकारान्त शब्दाः भवन्ति तत्र स्वयमेव अतः इति अकारान्त शब्द विवक्षित टाप् भवत्येव। तेन कारणेन तत्र वस्तुतः एतस्य आवश्यकता नास्ति इति तत्र एवमस्ति। अस्तु नाम एवं भवति। ज्येष्ठा कनिष्ठा, प्रथम उत्पन्न स्त्री सन्तानमस्ति ज्येष्ठा, अन्तिमम् उत्पन्नं स्त्री सन्तानमस्ति कनिष्ठा इत्यर्थे पुनः मध्यमा, मध्ये उत्पन्न स्त्री सन्तानमस्ति मध्यमा इति ज्येष्ठशब्दः, कनिष्ठशब्दः, मध्यमशब्दः। तत्र पुंयोगेपि तत्र किं भवति? टाप् एव भवति इति तत्र अदन्तमस्ति। तथापि तत्र टाप् भवति, परन्तु ज्येष्ठस्य स्त्री पुंयोगः, ज्येष्ठस्य स्त्री किं भवति? पुंयोगः आख्याताम् इति कृत्वा
ज्येष्ठी इति रूपं नास्ति, ज्येष्ठा इत्येव भवति, तदर्थम् अत्र गणे पठितमस्ति। अन्यथा किं पश्यतु, एतत् बहु स्त्रीप्रत्ययप्रकरणम् इति बहु इण्ट्रेस्टिङ्ग् अस्ति, वस्तुतः विचित्रमस्ति एतत् सर्वं। पश्यतु, ज्येष्ठा इत्येव वयं वदामः, ज्येष्ठी इति प्रयोगः वस्तुतः भवितुमर्हति खलु, कारणं ज्येष्ठस्य स्त्री, ज्येष्ठस्य स्त्री तर्हि पुंयोगः, यदा शूद्रस्य स्त्री शूद्री, गोपस्य स्त्री गोपी, एवं ज्येष्ठस्य स्त्री ज्येष्ठी, तथा न भवति। ज्येष्ठस्य स्त्री ज्येष्ठा भवति, ज्येष्ठस्य स्त्री ज्येष्ठा भवति, तदर्थम् अत्र गणे अयं शब्दः दत्तः, ज्येष्ठा इति भवति। एवं कनिष्ठस्य स्त्री, मध्यमस्य स्त्री मध्यमा, कनिष्ठस्य स्त्री कनिष्ठा इति पुंयोगे अपि तत्र किं भवति, तापु प्रत्ययः भवेत्। तदर्थम् एते शब्दाः गणे पठिताः भवन्ति, एते शब्दाः गणे पठिताः। कोकिला इति शब्दः अस्ति, कोकिला इति शब्दः अस्ति, तत्र किमस्ति, पुंयोगादाख्यायाम् इति सूत्रेण तत्र किं भवितुमर्हति, ङीष् प्रत्ययः भवितुमर्हति, तत् मा भवतु इति कृत्वा कोकिला इति। पुंस्कोकिलः इति शब्दः प्रयोगः अस्ति, तत् पुनः अग्रे, कोकिलशब्दः तत्र चर्चायाम् अस्ति, पुंयोगादाख्यायाम् इत्यत्र कोकिलशब्दः तत्र पुनः चर्चायाम् अस्ति, तदा तस्मिन् सन्दर्भे वयं पश्यामः। इदानीं किं ज्ञातव्यं, कोकिलशब्दः जातिलक्षणशब्दः, जातिलक्षणशब्दः अस्ति इति कृत्वा जातेरस्त्रीविषयादिति सूत्रेण तत्र किं भवितुमर्हति, जातिविशिष्टः शब्दः अस्ति, जातेरस्त्रीविषयात् प्राप्तस्य ङीष् प्रत्ययस्य तत्र किं भवति, बाधनार्थम् अत्र अयं शब्दः स्वीकृतः अस्ति गणे इति तावदस्ति। एतस्मिन् प्रकरणे अन्तिमं वार्तिकं मूलान्नञः इति वार्तिकं। मूलान्नञः वार्तिकस्य अन्वयः अस्ति, नञः परात् मूलात् ताप् स्यात् इति वार्तिकस्य अर्थः। नञः परात् मूलात् ताप् स्यात् इति वार्तिकस्य अर्थः। पश्यतु, नञः परः यः मूलशब्दः अत्र एवमपि अस्ति, पश्यतु, तत् तिष्ठतु, अविद्यमानं मूलं यस्याः इति विग्रहे नञो अस्त्यर्थानां वाच्यो वाच उत्तरपदलोपः इति तत्र बहुव्रीहि समासः, बहुव्रीहि समासः। अविद्यमानं मूलं यस्याः इति तत्र विग्रहवाक्यं किमस्ति, अविद्यमानं मूलं यस्याः, नञो अस्त्यर्थानां वाच्यो वा च उत्तरपदलोपः इति वार्तिकमस्ति। तेन वार्तिकेन अहम् एतत् सर्वं विवरणं कर्तुं न शक्नोमि, कारणं तत् सर्वं बहु दीर्घविवरणं भवति। ये छात्राः मम तद्धितवर्गम् उपविष्टाः ते कदाचित् जानन्ति एतत् सर्वम्, अन्यथा भवन्तः तद्धितप्रकरणं पश्यन्तु, कारणम् अहं पूर्णविवरणं कर्तुं गच्छामि चेत् एषः मासचतुष्टयेपि स्त्रीप्रत्ययप्रकरणं समाप्तं न भवति। तेन कारणेन मम छात्राः परीक्षार्थिनः सन्ति, तेन कारणेन अहं किञ्चित् वेगेन गच्छामि। तत्र उत्तरपदलोपः इति वार्तिकेन तत्र किं भवति, तत्र अमूलशब्दः भवति, अमूलशब्दः भवति, तस्मात् टापु प्रत्ययः भूत्वा तत्र किं भवति, अमूला इति शब्दः भवति, अमूला इति शब्दः भवति। तदेव तत्र उक्तं, तत्र किमस्ति, मूलान्नञः इति अस्ति, अमूला इति शब्दः, अमूला इति शब्दः तत्र निष्पद्यते। तत्र तावदेव, तत्र अमूला इत्युक्ते जडरहित काचित् लता, जडरहित काचित् लता, औषधविशेषः अमूला इति औषधविशेषः, तावदेव अहं तस्मिन् विषये जानामि। एतेन सह अजाद्यतष्टाप् इति सूत्रस्य पूर्णं विवरणं समाप्तम्। अग्रिमं सूत्रं ऋण्येभ्यो ङीप् इति सूत्रमस्ति। ऋण्येभ्यो ङीप् इति सूत्रं वस्तुतः
तत्र स्त्रीलिङ्गप्रकरणे स चर्चितः विषयः ऋकारान्त नकारान्त शब्देभ्यः ङीप् प्रत्ययः भवति इति कृत्वा यद् सूत्रमस्ति तद् अहं पश्यामि अजन्त स्त्रीलिङ्गप्रकरणे अथवा हलन्त स्त्रीलिङ्गप्रकरणे वा इदं सूत्रं अजन्ते चर्चितं। कुत्र अस्ति? अजन्ते अजन्ते अजन्त पुल्लिङ्ग स्त्रीलिङ्गप्रकरणे इदं सूत्रं चर्चितमस्ति इति कृत्वा अत्र एतस्य चर्चा नास्ति। परन्तु अजन्त स्त्रीलिङ्गप्रकरणं ये न पठितवन्तः तेषां कृते अहम् एतस्य विवरणं करिष्यामि। श्वस्तनवर्गे वृण्णेभ्यो ङीप् इति सूत्रेण सह वयं पुनरारम्भं कुर्मः। अद्य अजाद्यदष्टाप् इति सूत्रम् अत्र इदानीं समाप्तम्। शान्तिमन्त्रेण अलङ्क्रियते। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।